वे नमः ॐ नमो भगवते वासुदेवाय धन्वन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्त्रये कृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ॐ नमो भगवते वसुदेवाय धन्वन्तये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रयीलोक्यनाथाय श्रीमहाविष्णवे नमः वासुदेवाय धन्वन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः सुदेवाय धन्मन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः नमो भगवते वासुदेवाय धन्वन्त्रये अमृतकलशहस्ताय सर्वमयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः वते वासुदेवाय धन्वन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः सुदेवाय धन्मन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः भगवते वासुदेवाय धन्वन्त्रये अमृतकलशहस्ताय सर्वामयविनाशनाय कैलोक्यनाथाय श्रीमहाविष्णवे नमः भगवते वासुदेवाय धन्वन्त्रये